आम्नाय स्तोत्रम् चतुर्दिक्षु प्रसिद्धासु प्रसिद्ध्यर्थं स्वनामतः चतुरोधमठान् कृत्वा शिष्यान् संस्थापयद्विभुः चकार संज्ञामाचार्याश्चतुरां नामभेदतः क्षेत्रं च देवतां चैव शक्तिं तीर्थं पृथक् पृथक् सम्प्रदायं तथाम्नाय भेदं च ब्रह्मचारिणाम् एवं प्रकल्पयामास लोकोपकरणाय पै दिग्भागे पश्चिमे क्षेत्रं द्वारका शारदामठः कीटवालः सम्प्रदायास्तीर्थाश्रमपदे उभे देवसिद्धेश्वरशक्ति भद्रकालीति विश्रुता स्वरूपब्रह्मचार्याख्या आचार्यः पद्मपादकः विख्यातं गोमतीतीर्थं सामवेदस्य तद्गतं जीवात्मपरमात्मैक्या बोधो यत्र भविष्यति विख्यातं तन्महावाक्यं वाक्यं तत्त्वमसीति च द्वितीयः पूर्वदिग्भागे गोवर्धनमठः स्मृतः भोगवालः सम्प्रदायास्तत्रारण्यवसे पदे तस्मिन् देवो जगन्नाथः पुरुषोत्तमसंज्ञितः क्षेत्रं च वृषला देवी सर्वलोकेषु विश्रुता प्रकाशब्रह्मचारीति हस्तामलकसंज्ञितः आचार्यः कथितस्तत्र नाम्ना लोकेषु विश्रुतः ख्यातं महोदधिस्तीर्थं ऋग्वेदसमुदाहृतः महावाक्यं च तत्रोक्तं प्रज्ञानं ब्रह्म चोच्यते उत्तरस्यां श्रीमठस्य क्षेत्रं बदरिकाश्रमम् देवो नारायणो नाम शक्तिपूर्णगिरीति च सम्प्रदायो नन्दवालस्तीर्थं चालकनन्दिका आनन्दब्रह्मचारीति गिरिपर्वतसागराः नामानि तोटकाचार्यो वेदोधर्वणसंज्ञिकः महावाक्यं च तत्रायमात्मा ब्रह्मेति कीर्त्यते तुरीयो दक्षिणस्यां च शृङ्गेर्यां शारदामठः महालामलहानिकरं लिङ्गं विभाण्डकसुपूजितं यत्रास्ते ऋष्यशृङ्गस्य महर्षेराश्रमो महान् वराहो देवता तत्र रामक्षेत्रमुदाहृतं तीर्थं च तुङ्गभद्राख्यं शक्तिश्रीशारदेति च आचार्यस्तत्र चैतन्य ब्रह्मचारीति विश्रुतः वार्तिकादिब्रह्मविद्या कर्तायो मुनिपूजितः सुरेश्वराचार्य इति साक्षात् ब्रह्मावतारकः सरस्वतीपुरी चेति भारत्यारण्यतीर्थको गिर्याश्रममुखानि स्युः सर्वनामानि सर्वदा सम्प्रदायो भूरिवालो यजुर्वेद उदाहृतः अहं ब्रह्मास्मीति तत्र महावाक्यमुदीरितं चतुर्णां देवताशक्तिक्षेत्रनामान्यनुक्रमात् महावाक्यानि वेदांश सर्वमुक्तं व्यवस्थया इति श्रीमत्परमहंसपरिव्राजकभूपतेः अम्नाय स्तोत्रपठनादिहामुत्र च सद्गतिं प्राप्यान्ते मोक्षमाप्नोति देहान्ते नात्र संशयः इत्याम्नाय स्तोत्रं सम्पूर्णम्।